श्रीगुरुभ्यो नमः। मम नाम माचर्ल उमामहेश्वरराव। अहं केन्द्रीयसंस्कृतविश्वविद्यालये शृङ्गेरीस्थ श्रीराजीवगान्धीपरिसरे साहित्यविभागे अतिथि अध्यापकरूपेण कार्यं कुर्वन् अस्मि। सम्प्रति कोशनिर्माणे अवधेयांशाः इति विषयमुद्दिश्य ब्रवीमि। कोशनिर्माणे अवधेयांशाः। मानवस्य प्रगतेः प्रधानभूमिकां वहति भाषा। सैषा लिपिरूपमवाप्य विश्वस्य वैज्ञानिकप्रस्थाने प्रकृष्टसाधनमभूत्। सा च भाषा भौगोलिकस्थितिमनुसृत्य बहुरूपताम् अलभत। क्रमशः तत्तत्प्रदेशे काचित् विशिष्टा संस्कृतिरपि विलसिता वर्तते। तया संस्कृत्या भाषायाम् अनेकपरिणामाः सञ्जाताः। सामाजिक-राजनैतिकादिषु परिणतिरासीत्। तदनु समाजश्रेयसे बह्वीषु भाषासु विभिन्नग्रन्थाश्च विलसिताः सन्ति। अद्यत्वे यत्र विश्वं भवत्यद्भुतमेकनीडम् इति रवीन्द्रनाथठागोर् महापुरुषोक्तरीत्या ज्ञानप्रपञ्चे एकत्वं दृश्यते। अर्थात् तत्तद्भाषायां विद्यमानसाहित्याय वैज्ञानिकविषयेभ्यश्च विश्ववेदिकायां समुचितं स्थानं दीयमानम् अस्ति। तस्मात् विभिन्नभाषासु विद्यमानसाहित्यस्य भाषान्तरीकरणस्य आवश्यकतां नितरां पश्यामः। अपि च तत्तद्देशभाषासु संसिद्धसाहित्यस्याप्यनुवादो भवेत्। तदर्थं विशिष्टं शब्दज्ञानं प्रथमं सम्पादयेत्। तादृशं शब्दज्ञानं विविधकोशैर्लभ्यते। अतः अहमधुना कोशनिर्माणे अवधेय अंशान् उद्दिश्य प्रस्तौमि। संस्कृतभाषायां विभिन्नाः कोशाः सन्ति, यैः शब्दानां भेदाः, प्रयोगाः, अर्थाः, इतिहासः च सुविस्तृततया वर्ण्यन्ते। एते कोशभेदाः भाषाप्रयोगे अध्ययनस्य विविधक्षेत्रेषु च सहायकाः भवन्ति। अत्र प्रमुखाः कोशभेदाः सूच्यन्ते। सामान्यशब्दकोशः, जनरल् लेक्सिकान्। सामान्यशब्दकोशः एकः साधारणः कोशः अस्ति, यत्र सर्वसामान्यः शब्दः, तस्य अर्थः, प्रयोगः च निर्दिश्यते। उदाहरणं वी.एस्. आप्टे संस्कृताङ्ग्लकोशः तथा मोनियर् विलियम्स् संस्कृताङ्ग्लकोशः। विशेषशब्दकोशः, स्पेशलैज्ड् लेक्सिकान्। अयं कोशप्रकारः कस्यचित् विशेषविषयस्य शब्दानां सङ्कलनाय निर्मितः अस्ति। विज्ञानम्, आयुर्वेदः, नाट्यशास्त्रम् इत्यादिषु विषयेषु अनेन प्रकारेण विशेषशब्दकोशाः उपलभ्यन्ते। उदाहरणं रसविज्ञानं विज्ञानकोशः, डाक्टर् रामचन्द्र गड्करी। आयुर्वेदः, फार्मलाजिकल् of Ayurvedic medicinal plants, Professor P.V. Sharma. आयुर्वेदः, फार्माकोलॉजी of Ayurvedic medicinal plants, Professor P.V. Sharma. नाट्यशास्त्रं, नाट्यशास्त्रकोशः, आचार्यः पारस्करः तथा आचार्य राधावल्लभत्रिपाठी। धातुकोशः, वर्बल् डिक्शनरी। अत्र संस्कृतधातुभ्यः उत्पन्नाः शब्दाः सङ्कलिताः भवन्ति। धातवः, तेषाम् अर्थाः, रूपविकासः च अत्र विस्तरेण दृश्यन्ते। उदाहरणं महर्षिपाणिनेः धातुपाठः। निघण्टुः, एटिमोलाजिकल् आर् ट्रेडिशनल् लेक्सिकान्। निघण्टवः संस्कृतभाषायाः अतिप्राचीनाः शब्दकोशाः सन्ति, यैः वैदिकशब्दानां यथार्थार्थाः, पर्यायाः च सूच्यन्ते। उदाहरणं ऋग्वेदीयनिघण्टुः, यः वैदिकपदव्याख्यानाय प्रसिद्धः अस्ति, यास्कमहर्षेः निरुक्तम्। पर्यायकोशः, थीसस् आर् सिनोनिम् डिक्शनरी। पर्यायशब्दानां सङ्कलनं क्रियते। उदाहरणम् अमरकोशः। अर्थान्तरकोश, डिक्शनरी आफ् मल्टिपल् मीनिङ्ग्स्।
अस्मिन् प्रकारे एकस्य शब्दस्य विभिन्नार्थाः प्रदर्श्यन्ते। उदाहरणं शब्दार्थचिन्तामणिः, यत्र बहवः शब्दार्थाः स्पष्टतया लिखिताः सन्ति। सन्दर्भकोशः, काण्टेक्चुवल् डिक्षनरी, अत्र शब्दानां प्रयोगः, वाक्यरचना तथा अर्थभेदाः सन्दर्भानुसारं यथास्थानं निर्दिश्यन्ते। विशेषतः साहित्ये, भाष्ये च अनेन प्रकारेण कोशाः सहायकाः भवन्ति। उदाहरणं शब्दकल्पद्रुमः। उपसर्गप्रत्ययकोशः, डिक्षनरी आफ् प्रिफिक्सेस् एंड सफिक्सेस्। अस्मिन् कोशे उपसर्गाणां प्रत्ययानां च प्रयोगः, तेषां विभिन्नार्थाः तथा शब्दनिष्पत्तिः, वर्ड डेरिवेशन् विस्तरेण वर्ण्यते। अयं संस्कृतशब्दनिर्माणे अतीव उपयोगी भवति। उदाहरणम् उपसर्गप्रत्ययकोशः, आचार्यः रामचन्द्रशुक्लः। व्युत्पत्तिकोशः, एटिमोलॉजिकल डिक्षनरी। अस्मिन् कोशे शब्दानां उत्पत्तिः, विकासः तथा ऐतिहासिकता वर्ण्यते। संस्कृतभाषायाम् अस्य कोशभेदस्य प्रमाणकोशः अद्यापि भवति। उदाहरणं व्युत्पत्तिचन्द्रिका तथा अमरकोशादयः। शब्दसङ्ग्रहः, ग्लोसरी, एकस्य विशेषग्रन्थस्य वा विषयस्य प्रमुखशब्दानां तथा तेषां संक्षिप्तव्याख्यानां संग्रहः। उदाहरणं ध्वन्यालोककोशः, आचार्यः राणीसदाशिवमूर्तिः। एते कोशभेदाः संस्कृतभाषायाः विविधरूपेण अध्ययनाय उपयुक्ताः सन्ति। एतेषां सहायतया संस्कृतभाषायाः शब्दसम्पदं, व्याकरणं तथा व्युत्पत्तिं सुगमतया ज्ञातुं शक्यते। कोशनिर्माणद्वैविध्यं, प्रायोगिककोशः, सिद्धान्तकोशः। प्रायोगिककोशः, कोशनिर्माणक्रमेऽस्मिन् प्रथमतः अनुसरणीयानि सोपानानि: पदसङ्ग्रहणं, वर्गीकरणम्, अर्थलेखनं, विवरणं, श्रेणीविभागः, पारिभाषिकपदानाम् आवलिः इत्यादीनि। सिद्धान्तकोशः, निघण्टुनिर्माणेऽस्मिन् सैद्धान्तिकप्रामाणिकता तथा साङ्केतिकपरिज्ञानस्य प्राधान्यं भवति। प्रायोगिककोशे अनुसरणीयानि सोपानानि: कोशे कस्य शब्दस्य समावेशः करणीयः, कस्मिन् अर्थे करणीयः इत्यस्य निर्णयः अत्र प्रमुखः। विविधपुस्तकेभ्यः, लेखाभ्यः, पत्रिकाभ्यः, सम्भाषणेभ्यः, एन्सैक्लोपीडियादिमूलेभ्यः पदानि सङ्गृहीतव्यानि। समानार्थकपदानि, स्थानीयभाषासम्बद्धपदानि, साङ्केतिकपदानि विभिन्नभाषास्तरेभ्यः सङ्करणीयानि। अर्थनिर्देशः, डेफिनिशन् रैटिङ्ग्, प्रत्येकं शब्दस्य अर्थं स्पष्टतया, संक्षिप्ततया तथा सुलभरीत्या निर्दिश्यते। इदं कार्यं शब्दस्य प्रयोगं, यथावश्यकं सन्दर्भं च अधिकृत्य क्रियते। उदाहरणार्थं शब्दस्य भिन्नार्थानां यथासम्भवम् उपयुक्तम् अवतारणम् आवश्यकम् अस्ति। यथा हरिः इत्यस्य विष्णु, सिंह, वानर, चन्द्र, सूर्य, अश्वादयः अर्थाः। प्रायोगिकदृष्टान्तः, यूसेज् एक्साम्पल्स्। कोशे शब्दस्य प्रयोगः केन प्रकारेण करणीयः इति यावत् एकस्मिन् सन्दर्भे प्रदर्शयन्ति। अनेन प्रयोगं सुगमं कर्तुं शक्यते। विशेषतः अध्ययनाय पाठकानां कृते उपयोगी भवति। उच्चारणसङ्केतः, प्रोनौन्सियेशन् गैड्। यदि उच्चारणं कठिनं वा वैविध्यम् अस्ति तर्हि उचितः सङ्केतः प्रदत्तः भवति। एतदर्थं ध्वन्यात्मकसङ्केताः वा उच्चारणविधयः प्रदर्शिताः भवन्ति। व्युत्पत्तिः, एटिमालजि, शब्दस्य उत्पत्तिः, विकासः च प्रदर्श्यते, यया पाठकाः तस्य ऐतिहासिकम् अर्थमपि ज्ञातुं शक्नुवन्ति। संस्कृतशब्दानां व्युत्पत्तिः, तद्भवस्तत्सम प्राकृतिकशब्दरूपाणां परिचयश्च अत्र सुबोधः अस्ति। समशब्द विरुद्धशब्दप्रदानं, सिनोनिम्स् एंड एंटोनिम्स्। शब्दस्य समानार्थक तथा विपरीतार्थक शब्दानां संग्रहः पाठकानां विचारविस्ताराय साहाय्यं स्यात्। भाषागतपरीक्षाः, लैंग्वेज स्टैंडर्डाइजेशन। कोशनिर्माणे भाषायाः मानकीकरणं, स्टैंडर्डाइजेशन आवश्यकं भवति, यत् सर्वत्र समानः प्रयोगः भवेत्। विशेषतः संस्कृतभाषायाः प्राचीननूतनरूपाणां भेदानुसारं समानरूपेण लेखनं च कर्तुं प्रयत्नः क्रियते। प्रमाण्यं,
अथॉरिटी एंड क्रेडिबिलिटी। कोशः प्रामाणिकः भवेत्। कोशनिर्माणे विद्वज्जनानां योगदानं प्रामाणिकग्रन्थानाम् अध्ययनं च आवश्यकं भवति, यथा तस्य प्रामाणिकत्वं सिद्ध्यति। विकासशीलता अडाप्टिबिलिटी। भाषा निरन्तरं विकसति, अतः कोशे अपि नवीनशब्दाः नवप्रयोगाः समयानुसारं समाविष्टाः भवन्ति। इत्थं कोशस्य प्रासङ्गिकतायाः रक्षणम् अत्यावश्यकं भवति। एते अवधेयांशाः कोशनिर्माणे समाविष्टाः सन्ति, यैः कोशः उपयोगी प्रामाणिकश्च भवेत्। कोशनिर्माणस्य प्रधानता। संस्कृते कोशनिर्माणस्य लेक्सिकोग्रफी प्राधान्यं बहुविधम् अस्ति। विशेषतया संस्कृतस्य शिक्षणं तथा अध्ययनं समर्थयति। एतस्य कोशनिर्माणस्य प्रमुखानि कारणानि एवं सन्ति। ज्ञानस्य संरक्षणं। कोशनिर्माणेन प्राचीनग्रन्थेषु विद्यमानं ज्ञानं संरक्षितं भवति। शब्दानाम् अर्थाः, तेषां व्युत्पत्तयः तथा तेषां पारम्परिकाः प्रयोगाश्च कोशे सुरक्षिताः भवन्ति। येन छात्राः तात्कालिकज्ञानं समधिगच्छन्ति। अर्थवैविध्यस्य स्पष्टता। संस्कृते एकस्य शब्दस्य बहवः अर्थाः सन्ति, ये सन्दर्भानुसारं विभिन्नाः भवन्ति। कोशः तेषाम् अर्थवैविध्यस्य स्पष्टीकरणं करोति, येन पाठकाः वा छात्राः पाठ्यांशान् सुष्ठु अवगच्छन्ति। संस्कृतव्याकरणस्य अवगमः। पाणिनीयव्याकरणादिषु कोशस्य साहाय्येन शब्दरूपाणां तथा धात्वर्थानां प्रयोगः सुगमः भवति। विशेषतः धातुपाठादिकोशाः व्याकरणस्य पाठने अत्यन्त उपयोगिनः भवन्ति। धार्मिक-दार्शनिक-अध्ययनं। संस्कृतं हिन्दु बौद्ध जैनादि धर्मग्रन्थेषु उपनिबद्धं वर्तते। तत्तद्ग्रन्थानाम् अवगमनाय कोशग्रन्थाः अत्यन्तम् उपकुर्वन्ति। सांस्कृतिकम् ऐतिहासिकं च अध्ययनं। संस्कृतकोशे बहवः शब्दाः प्राचीनभारतीयसंस्कृतौ ज्ञानविज्ञानस्य विविधान् पक्षान् दर्शयन्ति। तस्मात् सांस्कृतिक-ऐतिहासिकाध्ययने अपि साहाय्यकं भवति। शिक्षणस्य साधनं। परम्परागतशिक्षायाम् अमरकोशः, मेदिनीकोशः, वैजयन्तीकोशः, हलायुधकोशः, विश्वकोशादयः अध्ययने वेगवर्धनाय परिशीलनीयाः सन्ति। एतैः कोशग्रन्थैः छात्राः लिङ्ग वचन अर्थपुरस्सरं तत्तच्छब्दान् ज्ञातुमर्हन्ति। अतः कोशनिर्माणं विविधभाषाणां भारतीयसंस्कृतेश्च ज्ञानपरम्परायाः परिरक्षणे प्रधानं पात्रं भवति इत्यत्र नास्ति संशीतिलेशः। धन्यवादाः।